नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ त्रयोदशोऽध्यायः। सूत उवाच निशम्य कौशारविणोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभावो भगवत्यधोक्षजे प्रष्टुं पुनस्तं विदुरप्रचक्रमे। विदुर उवाच केते प्रचेतसो नाम कस्यापत्यानि सुव्रता कस्यान्ववाये प्रख्याताः कुत्र वा सत्रमासद। मन्ये महाभागवतं नारदं देवदर्शनं येन प्रोक्तक्रियायोगः परिचर्या विधिर्हरेः स्वधर्मशीलै पुरुषैर्भगवान् यज्ञपूरुषः युज्यमानो भक्तिमदा नारदेनेरिदः किल यास्ता देवर्षिणा तत्र वर्णिता भगवत्कथाः मह्यं शुश्रूषवे ब्रह्मन् कार्तन्येनाचष्टुमर्हसि। मैत्रेय उवाच ध्रुवस्य चोल्कलपुत्रः पितरि प्रस्थिदेवनं सार्वभौमश्रियं नैचद् अधिराजासनं पितुः स जन्मनोपशान्तात्मा निस्सङ्गः समदर्शनः ददर्श लोके विततम् आत्मानं लोकमात्मनि आत्मानं ब्रह्म निर्वाणं प्रत्यस्मिद विग्रहम् अवबोधरसैकात्म्यम् आनन्दमधुसूतसन्दतम् अव्यवच्छिन्न योगाग्निर्दिग्नः कर्ममलाशयः स्वरूपम् अवरुद्धानो नात्मनोऽन्यं तदैक्षत जडान्तबधिरोन्मत्तं तमुन्मूकाकृतिरत्मनिति लक्षितपदि बालानां प्रशान्तार्चिरवानलः मत्वा तं जडमुत्तमं कुलवृद्धा समन्त्रिणः वत्सरं भूपतिं चर्युर्अववीयं सम्भ्रमे सुदं स्वर्वर्वीधिर्वत्सर सृष्टा भार्यासूतश्चडात्मजान् पुष्पार्णं तिक्मदक्केदं च इक्षमूर्जं वसुञ्जयं पुष्पार्णस्य प्रभा भार्या दोषा च द्वे बभूवतुः प्रातर्मध्यन्दिनं सायम् इति ह्यासन् प्रभासुदाः प्रदोषो निशितो व्युष्ट इति दोषासुदास्त्रयः व्युष्टः सुदं पुष्करिण्यां सर्वतेजः समाददे चक्षुः सुतमाकूत्यां पत्न्यामनुमवापः मनोरसुतमहिषी विरजानद्वलासुतान् पुरुं कुत्संत्रितं द्युम्नन् सत्यवन्दं मृदं व्रतम् अग्निशोममतीरात्रं प्रत्युप्नं शिबिमुल्मुखम् उल्मुखो जनयत्पुत्रान् पुष्करिण्यां षडुत्तमान् अङ्गं सुमनसं ख्यात्यं क्रतुमङ्गलिसंगयम् सुनिधाङ्गस्य या पत्नी शुचिवेवेन मुल्बणम् यद्यौशील्यात् स यराजर्षिर्निर्विण्णो निरगात् पुरात् यमङ्गशेपुकुपिता वाग्वग्रामुनयः किल गदासोस्तस्य भूयस्ते नमन्धुर्दक्षिणं करम् अराजके तदा लोके भस्युभिः पीडिता प्रजाः जातो नारायणांशेन पृथुराध्यक्षितीश्वरः। विदुर उवाच तस्य शीलनिधे साधोर्ब्रह्मण्यस्य महात्मनः राज्ञः कथमभूदुष्टा प्रजा यद्विमनाययौ किं वराहो वेन उद्दिश्य ब्रह्मदण्डमयुयुजन् दण्डवत् व्रतधरे राज्ञि मुनयो धर्मकोविदाः नावध्येय प्रजापालक प्रजाभिरखवानपि यदस्य लोकपालानां बिभर्त्यो जत्स तेजसा एतदाख्याहि ब्रह्मन् सुनीतात्मज चेष्टितं श्रद्धदानाय भक्ताय त्वं परावरवित्तमः। मैत्रेय उवाच अङ्गोष्वमेधं राजर्षिर्राजकार महाक्रतुं नागजग्मुर्देवदास्तस्मिन्नाहूता ब्रह्मवादिभिः तमुचुर्विस्मितास्तत्र यजमानमधर्द्विजः हवीषि हूयमानानि न ते गृह्णन्ति देवताः राजान् हविष्य दुष्टानि श्रद्धाया साधितानि ते छन्दास्य यान्तयामानि योजितानि धृतव्रतैः न वेदामेकदेवानां हेलनं वयमन्वपि यन्न गृह्णन्ति भागान् स्वान्येदैवा कर्मसाक्षिणः। मैत्रेय उवाच अङ्गो द्विजवजः श्रुत्वा यजमानसुधर्मनाः तत्प्रष्टुं व्रज्यजद्वाचं सद्यस्यांस्तदुनाज्ञया नागचन्द्याकुदा देवा न गृह्णन्ति ग्रहानिह
सदस्पत्तयो ब्रूद किमवद्यं मया कृतम् सदसस्तत्तय ऊजुः नरदेवेके भगवतो नाकं तावन्मनाक्षितम् अस्त्येकं प्राक्तनमखं यदि ह्येदृक्त्वमप्रजः तदा साधय भद्रं ते आत्मानं सुप्रजं नृप इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुक् तदा स्वभागदेनानि गृह्णीयन्त्यधि दैवौकसः यदज्ञपूरुषः साक्षात् पत्याय हरिर्वृतः तास्तां कामान् हरिर्दद्यान् आद्यान् यान् कामयते जनक आराधितो यदैवेश्वैष तदा पुंसां हलोदयः इति व्यवसिता विप्रा तस्य राज्ञ प्रजायतये पुरोडाशं निरवपन् शिपिविष्टाय विष्णवे तस्मात् पुरुष उत्तस्तौ हेममाल्यमलाम्बरम् हिरण्मयेन पात्रेण सिद्धमादाय पायसं स विप्रानुमदो राजा गृहीत्वाञ्जलिनौ दजम् अविक्राय मुदा युक्तः प्रादात् पत्न्या उदारधीः साकल्पुं सवनं राज्ञी प्राश्य वै पत्युराददे गर्भं कालम् उपावृत्ते कुमारं सुषुवे प्रजा सबाल एव पुरुषो मातामहमनुव्रतः अधर्मां शोभतभं मृत्युं तेनाभवद धार्मिकः सशरासनमुद्यम्य मृगयुर्वनगोचरः हन्त्यसाधुर्मृगान् दीनान् वेणो सावित्यरौ जनः आक्रीडे क्रीडतो बालान् वयस्यानधिदारुणः प्रसह्यन्निरनुक्रोश पशुमारमरारयद् तं विचक्ष्य खलं पुत्रं शासनैर्विविधैर्नृपः यदा न शासितुं कल्पो वृषमासीत् समुर्धुर्मनः प्रायेणाभ्यर्चितो देवो ये प्रजागृहमेदिनः कदपत्यभृतं दुःखं येन विदन्ति दुर्भरम् यद पापीयसी कीर्तिरधर्मश्च महानृणान् यदो विरोध सर्वेषां यद आदिरनन्दकः कष्टं प्रजापदेशं वै मोहबन्धनमात्मनः दण्डितो बहुमान्येद यदर्था केशदा गृहाः कदपत्यं वरं मन्ये सदपत्याचुरं पदात् निर्विद्येत गृहामर्त्यो यत्क्लेशनिवहा गृहाः एवं स निर्विणमना नृपो गृहा निशीद उद्धाय महोदयोदयात् अलं दनिद्रोऽनुपलक्षितो नृभिर् हित्वा गदो वेन सुवं प्रसुप्तां विज्ञाय निर्विद्य गदं पदिं प्रजाः पुरोहिता मातृसुहृत्नादयः विजिज्ञुरुर्व्यामतिशोककातरा यदा निगूढं पुरुषं कुयो निगिनः अलक्षयन्तः पदवीं प्रजापतेर्हदोद्यमा प्रत्युपसृत्य ते पुरीं ऋषीन् समेतानभिवन्द्य साश्रवो न्यव्यदेयन् पौरव भर्तृविप्लवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे त्रयोदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।